श्रीगोपालविंशति। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे बृन्दावनचरं वल्लवीजनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणं। वाचं निजाङ्करसिकां प्रसमीक्षमाणो वक्त्रारविन्दविनिवेशितपाञ्चजन्यः। वर्णत्रिकोणरुचिरे वरपुण्डरीके बद्धासनो जयति वल्लभचक्रवर्ती। आम्नायगन्धिरुदितस्फुरिताधरोष्ठम् आस्राविलेक्षणमनुक्षणमन्दहासं गोपालडिम्भवपुषं कुहनाजनन्याः। प्राणस्तनन्धयमवैमि परं पुमांसम्। आविर्भवत्वनिर्भृताभरणं पुरस्तात् अकुञ्चितैकचरणं निभृतान्यपादं। दध्नानिमन्थमुखरेण निबद्धताळं नाथस्य नन्दभुवने नवनीतनाट्यं। हर्तुं कुम्भे विनिहितकरस्वादुहय्यङ्गवीनं दृष्ट्वा दामग्रहणचटुलां मातरं जातरोषां। पायादिशत्प्रतिचलितपदो नापगच्छन्न तिष्ठन् मिथ्यागोपः सपदि नयने मीलयन् विश्वगोप्ता। व्रजयोषिदपाङ्गवेदनीयं मधुराभाग्यमनन्यभोग्यमीडे। वसुधेववधूस्तनन्दयं तत् किमपि ब्रह्मकिशोरभावदृश्यं। परिवर्तितकन्धरं भयेन स्मितपुल्लाधरपल्लवं स्मरामि। विटपित्वनिरासकं कयोश्चित् विपुललोलूखलकर्षकं कुमारं। निकटेषु निशामयामि नित्यं निगमान्तैरधुनापि मृग्यमाणं। यमलार्जुनदृष्टबालकेलिं यमुनासाक्षिकयौवनं युवानं। पदवीमदवीयसीं विमुक्तेः अटवीसम्पदमम्बुवाहयन्तीं। अरुणाधरसाभिलाषवंशां करुणां कारणमानुषीं भजामि। अनिमेषनिषेवणीयमक्ष्णोः अजहद्यौवनमाविरस्तु चित्ते। कलहायितकुन्तलं कलापैः करुणोन्मादकविभ्रमं महो मे। अनुयायि मनोज्ञवंशनाळैः अवतु स्पर्शितवल्लवी विमोहैः। अनघस्मितनिशीतलैरसौ माम् अनुकम्पासरिदम्बुजैरपाङ्गैः। अधराहितचारुवंशनालाः मकुटालम्बिमयूरपिञ्छमालाः। हरिनीलशिलाविभङ्गनीलाः प्रतिभासन्तु ममान्तिमप्रयाणे। अखिलानवलोकयामि कालान् महिलाधीनभुजान्तरस्य यूनः। अभिलाषपदं व्रजङ्गनानाम् अभिलापक्रमदूरमाभिरूप्यं। हृदि मग्धशिखण्डमण्डनो लिखितः केन ममैष शिल्पिना। मदनातुरवल्लवाङ्गनावदनाम्भोजदिवाकरो युव। महसे महिताय मौलिना विनतेनाञ्जलिमञ्जनत्विषे। कलयामि विमुग्धवल्लवी वलया भाषितमञ्जुवेणुवे। जयति ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलयशिञ्जा शीतलैर्हस्तताळैः। अखिलभुवनरक्षागोपवेशस्य विष्णोः। अधरमणिसुधायामंशुवान्वंशुनाळः। चित्राकल्पश्रवसि कलयन् लाङ्गलीकर्णपूरं बर्होत्तं सस्फुरितचिकुरे बन्धुजीवं दधानः। गुञ्जाबद्धामुरसि ललितां धारयन् हारयष्टिं गोपस्त्रीणां जयति कितवः कोऽपि कौमारहारी। लीलायष्टिं करकिसलये दक्षिणेन्यस्य धन्याम् अंसे देव्यः पुलकरुचिरे सन्निविष्टान्यबाहुः। मेघश्यामो जयति ललितः मेखला दत्तवेणुः गुञ्जापीडस्फुरितचिकरो गोपकन्याभुजङ्गः। प्रत्यालीढस्थितिमशगतां प्राप्तगाढाङ्कपाणिं पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः। भस्त्रायन्त्रप्रणहितकरो भक्तजीवातुरव्यात् वारिक्रीडानिबिडवसनो वल्लवी वल्लभो नः। वासो हृत्वा दिनकरसुतासन्निधौ वल्लवीनां लीलास्मेरो जयति ललितामास्थितः कुन्दशाखां। सव्रीडाभिस्तदनुवसने ताभिरभ्यर्थ्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः। इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविनां स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम्। इत्यनन्यमनसा विनिर्मितां वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।